श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं सप्तत्रिंशः सर्गः। सकल दिगन्ततः कपिसैन्य समानयनार्थं दूतान् प्रेषयितुं सुग्रीवो हनुमन्तं नियुङ्क्ते। श्रुत सुग्रीव सन्देशाः कपयः सर्वतः सुग्रीवं समापतन्। नीलेनाग्रतः प्रेषिता दूताः सुग्रीवाय फलमूलाद्युवायनानि समर्पयन्तः सकल कपि समानयनं न्यवेदयन्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना हनुमन्तं स्थितं पार्श्वे वचनं देवमब्रवीत् छेदमब्रवीत् हनुमन्तं स्थितं पार्श्वे वचनं छेदमब्रवीत्। महेन्द्राहिमवद्विद्यै विद्यकैलासशिखरेषु च मन्दरे पाण्डुशिखरे पञ्चशैलेषु ये स्थिताः करुणादित्यवर्णेषु व्राजमानेषु नित्यशः पर्वतेषु समुद्रान्ते पश्चिमस्यां तु ये दिशि आदित्यभवने चैव गिरौ सन्ध्याभ्रसं निबे पद्माचलवनं भीमा संशिता हरिपुङ्गवाः आञ्जना भ्रुव सङ्काशाः कुञ्जरेन्द्र महौजसः अञ्जने पर्वते चैव ये वसन्ति प्लवङ्गमाः महाशैलगु गुहावासा वानरा कनकप्रभाः मेरुपार्श्वगताश्चैव ये च धूम्रगिरिं श्रिताः तरुणादित्यवर्णाश्च पर्वते ये महारुणे पिबन्तो मधुमैरेयं भीमवेगाः प्लवङ्गमाः वनेषु च सुरम्येषु सुगन्धिषु महत्सु च तापसाश्रमय तापसाश्रम रम्येषु वनान्तेषु समन्ततः तान् त्वमानतः क्षिप्रं पृथिव्यां सर्ववानरान् सामदानादिभिः कल्पैर्वानरैर्वेगवन्तरैः प्रेषिता प्रथमे ये च मया ज्ञाता महाजवाः त्वरणार्थं तु भूयस्त्वं सम्प्रेषय हरीश्वरान्। ये प्रसक्ताश्च कामेषु दीर्घसूत्राश्च वानराः इहा नयस्य तान् शीघ्रं सर्वानेव कपीश्वरान्। अहोभिर् दशाभिर्ये च नागच्छन्ति ममाज्ञया हन्तव्यास्ते दुरात्मानो राजशासनदूषकाः शतान्यथ सहस्राणि कोट्यश्च मम शासनात् प्रयान्तु कपिसिंहानां निदेशे मम ये स्थिताः मेघपर्वतसङ्काशाच्छादयन्त इवाम्बरम्। घोररूपा कपिश्रेष्ठा यान्तु यच्छासनादितः ते गतिज्ञा गतिं गत्वा पृथिव्यां सर्ववानराः आनयन्तु हरीन् सर्वान् त्वरिता शासनान् मम। तस्य वानरराज्यस्य राजस्य श्रुत्वा वायुसुतो वचः दिक्षु सर्वासु विक्रान्तान् प्रेषयामास वानरान्। ते पदं विष्णुविक्रान्तं ज्योतिरध्वरगाः प्रयाता प्रहिता राज्ञा हरयस्तु क्षणेन वै ते समुद्रेषु गिरिषु वनेषु च सरत्सु च वानरा वानरान् सर्वान् रामहेतोरचोदयन्। मृत्युकालोपमस्याज्ञां राजराजस्य वानराः सुग्रीवस्यायतु श्रुत्वा सुग्रीवभयशङ्किताः।
ततस्ते अंजन संकाशा गिरेस्तस्मान् महाबलाः तिस्रः कोट्यस् प्लवंगानां निर्ययुर्यत्र राघवः अस्तं गच्छति यत्र तस्मिन् गिरिवरे रताः सप्त संतप्ते हेमवर्णाभास् तस्मात् कोट्यो दशश्युताः कैलासशिखरेभ्यश्च सिंहकेसर वर्चसाम ततः कोटि सहस्राणि वानराणां समागमन फलमूलेन जीवन्तो हिमवन्तमुपाश्रिताः तेषां कोटि सहस्राणां सहस्रं समवर्तत अंगारक समानानां भीमानां भीमकर्मणां विंध्य वानरकोटीनां विंध्यवानरकोटीनां सहस्रान्यप पतन्द्रुतं क्षीरोदवेलानि लता तमालवनवासिनः नारिकेलासनाश्चैव तेषां संख्या न विद्यते वनेभ्यो गह्वरेभ्यश्च सरिद्भ्यश्च महाबलाः आगच्छद्वानरी सेना पिबन्तीव दिवाकरम् वेतु त्वरयितुं याता वानरा सर्ववानरान् ते वीरा हिमवच्छैलैः चैले ददृशुस्तं महाद्रुमं भास्मिन् गरिवरे पुण्ये यज्ञो माहेश्वरः पुरा सर्वदेव मनस्तोषो बभूवसु मनोरमः अन्ननिस्यन्दजातानि मूलानि च फलानि च अमृतस्वादु कल्पानि ददृशुस्तत्र वानराः तदन्न संभवं दिव्यं फलमूलं मनोहरं यः कश्चित् सहृतश्चानाति मा संभवति तर्पितः तानि मूलानि दिव्यानि फलानि च पलाशनाः औषधानि च दिव्यानि जगृहुर्हरिपुङ्गवाः तस्माच्च यज्ञायतनात् पुष्पाणि सुरभीणि च आनिन्युवानरा गत्वा सुग्रीवप्रियकारणात् ते तु सर्वे हरिवरा पृथिव्यां सर्ववानरान् सञ्चोदयित्वा त्वरितं यूतानां जग्मुरग्रतः तेन मुहूर्तेन कपय शीघ्रचारिणः किष्किन्धां त्वरया प्राप्ता सुग्रीवो यत्र वानरः ते गृहीत्वैषधि सर्वा फलमूलं च वानराः तं प्रतिग्राहमयामासुर्वचनं छेदमब्रुवन् सर्वे परिसृता शैला सरितश्च वनानि च पृथिव्यां वानरा सर्वे शासनात् शासनादुपयान्ति ते एवं श्रुत्वा ततो हृष्टः सुग्रीवप्लवगातिपः प्रतिजग्राह च प्रीतस्तेषां सर्वमुपायनम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे सप्तत्रिंशः सर्गः।